ओम मुनित्रयं नमस्कृत्य सुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति जनिर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुत्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य भुवादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र षड्विंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् षड्विंशे पाठे तत्र सर्वादौ अस्माभिः अतोयेयः इति सूत्रगतः विचारः कृतः। तत्र अतोयेयः इत्यस्मिन् सूत्रे वस्तुतः अस्माभिः सार्वधातुके इति अनुवृत्त्या यत् पदम् आनीयते सूत्रार्थकरणवेलायां तत्पदं कुतः अत्र आयाति इति विमर्शः तत्र क्रियते। तत्र तन्नाम चिकीर्ष्यात् इत्यत्रापि इयादेशः यथा न स्यात् तदर्थं सार्वधातुके इत्यस्य अनुवर्तनं तत्र भवति इति प्रयोजनं तत्र विस्तरेण दृष्टं। किञ्च इदमपि तत्र पठितं यत् मध्ये अपवादन्यायेन हि अतो लोपः एव बाध्येत भवेत् इत्यादौ तु परत्वात् दीर्घः स्यात्। नाम मध्ये अपवादाः पूर्वान् विधीन् बाधन्ते इति न्यायस्य उपस्थित्या मध्ये स्थितः अयम् अतोयेयः इति अपवादः अतो लोपः इत्यस्य एव बाधं कुर्यात् यदि सार्वधातुके इत्यस्य अनुवर्तनम् अत्र न स्यात्। अपि च भवेत् इत्यादौ तु परत्वात् दीर्घः इत्यपि तत्र उक्तं। नाम तत्र तु परत्वात् तत्र दीर्घः स्यात्, भवेत् इति न स्यात्, भवायात् इति किमपि अनिष्टं रूपं स्यात्। अतः तदिदं सर्वमपि अनिष्टं न लब्धं भवेत्। तदर्थं तत्र सार्वधातुके इति अनुवृत्तिः यदि उक्ता भवति तर्हि सर्वविधा अपि व्यवस्था अत्र जाता भवति इति विस्तरेण अस्माभिः तत्र पूर्वोत्तरपक्षोपस्थापनपूर्वकं व्याख्यायां तत्र पठितं। ततः तत्र अग्रे सूत्रम् अस्माभिः पठितं झेर्जुस्। नाम तत्र भवेत् इति रूपं साधयित्वा तदनन्तरं भवेताम् इति द्विवचने तस् इत्यस्य स्थाने तामादेशं च विधाय ततः परं झेर्जुस् इत्यपि बहुवचने अस्माभिः उसादेशविधायकं सूत्रं पठितं। तत्र लिङः झेर्जुस् स्यात् इति सूत्रस्य अर्थः दृष्टः। जुस् इत्यत्र जकारस्य इतसंज्ञा भवति, उस् इति अवशिष्यते। ततः तद् व्यासौडागमादिकं सर्वं कृतं भवति। तत्र भूया स् जुस् इत्यत्र सकारद्वयस्यापि निवृत्तौ भूया उस् इत्यवस्थायां तत्र पूर्वरूपमाशङ्क्य सूत्रमारब्धम् आशङ्काव्याजेन अथवा प्राप्तिव्याजेन उस्य पदान्तात् इति। तस्य सूत्रस्य अर्थः दृष्टः अपदान्तात् अवर्णात् उसि परे पूर्वरूपमेकादेशः स्यात् इति। नाम तत्र पूर्वरूपं यदि स्यात् तर्हि तत्र इष्टं रूपं न स्यात् इति। नाम या इति न लभ्येत, यस्य स्थाने इय इति आदेशः कर्तव्यः वर्तते। यतोहि इय इति आदेशं विना भवेयुः इत्यस्य रूपस्य सिद्धिः न शक्यते, सर्वथा न शक्यते। सम्यक्। अतः तत्र अपदान्तात् अवर्णात् उसि परे पररूपमेकादेशः स्यात् इति यदुक्तं तस्य विधानस्य अत्र प्राप्तिः भवति। तद्विधाने सति तस्य निवृत्त्युपायाः चिन्त्यमानाः सन्ति। तत्र प्राचीनस्य समाधानं दृष्टं। नाम प्राचीनाचार्याणां समाधानं तत्र मूले आदौ ग्रन्थकारेण उपस्थितं। तत्र उक्तं यत्
परत्वात् नित्यत्वात् च अतो येयः इति प्राञ्चः। नाम प्रकृते परत्वात् नित्यत्वात् च अतो येयः इति सूत्रं प्रवर्तते इति प्राञ्चः नाम प्राचीनाचार्यः कथयति। परन्तु तत्र सन्तुष्टः नास्ति ग्रन्थकारः। सः तत्र कथयति नाम परत्वात् प्रकृते नित्यत्वात् च नाम परत्वात् नित्यत्वात् च अतो येयः इत्यस्य प्रवृत्तिः न भवति, यतो हि अन्तरङ्गत्वम् उस्यपदान्तात् इत्यस्य वर्तते। अतः अन्तरङ्गत्वात् एतेनैव प्रवर्तनीयं तत्र उक्तं। तदेव तत्र पुनः अग्रे विचारः आरब्धः। तत्र उक्तं यत् यद्यपि अन्तरङ्गत्वात् पररूपं न्याय्यं तथापि यास् इत्येतस्य इय इति व्याख्येयम्। तथापि इति समाधानं तु अधुना पठनीयम् अस्ति, परन्तु अत्र उक्तं नाम प्रकृते परनित्यान्तरङ्गापवादानाम् इति शास्त्र इति वार्तिकबलात् परापेक्षया नित्यं नित्यापेक्षया च अन्तरङ्गस्य बलवत्वं भवति। प्रकृते तु अस्य तन्नाम अतो ये क्षन्तव्यः उस्यपदान्तात् इत्यस्य अन्तरङ्गत्वं भवति। अतः नित्यमपि प्रबाध्य परं वा नित्यं वा उभयमपि प्रबाध्य प्रकृते अन्तरङ्गशास्त्रस्य प्रवृत्तिः भवति। तस्मात् पररूपमत्र स्यादेव। पररूपं यदि स्यात् तर्हि यादेशः न स्यात् इति तत्र उक्तं। किञ्च अस्मिन्नेव सन्दर्भे तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः अस्माभिः इत्थं पठिताः। ननु पररूपम् अङ्गाधिकारस्थत्वात् ननु पररूपम् अङ्गाधिकारस्थत्वाभावात् अङ्गानपेक्षत्वात् अन्तरङ्गम् इयादेशस्तु आङ्गत्वात् प्रकृतिप्रत्ययो भयसापेक्षत्वात् बहिरङ्गः। एवं खलु। ततश्च परान्नित्यादपि इयादेशात् पररूपस्य अन्तरङ्गतया बलवत्वात् पररूपमेव इह स्यात् इति शङ्कते। यद्यपीति शङ्का च तत्र मूले उपस्थापिता एव। नाम यद्यपि अन्तरङ्गत्वात् पररूपं न्याय्यं परनित्यान्तरङ्गादिपरिभाषाबलात् तत्र ततः व्याख्याता उक्तं परिहरति नाम परिहारं करोति। प्राचीनस्य उत्तरं पूर्णतया परिहारः नास्ति। पूर्णतया परिहारः तु एवं ज्ञेयः। स च कथं सः अधुना उच्यमानः वर्तते। सम्यक्। अतः एतावान् विषयः नाम शङ्कोपस्थापनपरतया विमर्शः अस्माभिः गतपाठे कृतः। अयं च पाठः षड्विंशः पाठः अथवा षड्विंशतितमः पाठः अस्माकं क्रमे तत्र प्रवृत्तः। अधुना तावत् अस्माकं क्रमे तत्र सप्तविंशः पाठः अग्रे भवति आरब्धः। भुवादिप्रकरणस्य सप्तविंशतितमे अस्मिन् पाठे तदेव प्रकृते यत् समाधानम् अस्ति तद् वक्तव्यं, तज्ज्ञेयं वर्तते। कथयति तथापि इति मूले उक्तं खलु। पश्यन्तु, तथापि यास् इत्येतस्य इय इति व्याख्येयम् इति। कोऽर्थः? अर्थात् अतः यास् इयः इति पदच्छेदः। नाम अतो येयः इत्यत्र अस्माभिः वस्तुतः सामान्यतया पूर्वं कथं पदच्छेदः दृष्टः। अतः इति एकं पदम् अस्ति, पञ्चम्यन्तं वर्तते। या इति एकं पदं वर्तते, षष्ठ्यन्तं नाम लुप्तषष्ठीकं पदं वर्तते। इयः इति प्रथमान्तम्, इयः इति प्रथमाविभक्तेः एकवचनान्तं वर्तते। आहत्य त्रीणि पदानि अस्मिन् सूत्रे वर्तन्ते। एवं खलु। अतः प्रकृते नाम येषु
एवं रीत्या पूर्वम् अस्माभिः विग्रहः कृतः, तथा न विग्रहणीयम् इति कथयति अत्र। नाम अत्र कथं, नाम प्रकृते या समस्या उत्पन्ना वर्तते तस्याः समस्यायाः परिहाराय विग्रहः एव अन्यथा कर्तव्यः। कथं, नाम अन्येन प्रकारेण कर्तव्यः। कथम्, अतः यास् इयः इति पदच्छेदः, नाम एवं रीत्या अत्र त्रीणि पदानि कर्तव्यानि। कथयति यास् इति लुप्तषष्ठीकं पदम्। पूर्वं या इति पदं स्वीकृतम्, अधुना यास् इति लुप्तषष्ठीकं स्वीक्रियते। कथयति ततश्च अतः परस्य यास् इत्येतस्य इय स्यात् इति व्याख्येयम् इत्यर्थः। एवं खलु, नाम अतः परतः यः यास् वर्तते तस्य स्थाने इय इति व्याख्येयम्। सम्यक्। कथयति ननु लिङः सलोपो नन्त्यस्य इति सकारस्य लोपः यादेशं बाधित्वा नित्यत्वात् प्राप्नोति। एवं खलु, कस्याम् अवस्थायां, भू यास् तत्र उस्, सुट् तु अत्र न जातः, सत्यं मया पूर्वं सुट् द्वयम् उक्तं खलु, न, तस्य तु अत्र विषयः नास्ति। स तु तिथोः एव भवति, प्रकृते तु यासुट् तु भवत्येव। तर्हि भू यास् उस् तदेव, शप् अपि च गुणः अपि अवादेशोऽपि भव यास् तिप्। कथयति लिङः सलोपनन्त्यस्य इति सकारस्य लोपः इयादेशं बाधित्वा, नाम सकारस्य लोपः अस्ति, सः इयादेशं प्रबाध्य अथवा बाधित्वा नित्यत्वात् प्राप्नोति, नित्यत्वात् तस्य प्राप्तिः भवति। कथयति ततश्च यास् इत्यस्य इय इति कथं, यास् इत्यस्य इय इति न भवितुमर्हति खलु, कथम् उच्यते इत्यतः आह तत्रापि समाधानं कथयति। एवञ्चेति मूले पश्यामः, एवञ्च सलोपस्य अपवादः इय इति, एतदनन्तरं मूले तत्र पूर्णविरामः स्थापनीयः। एवञ्च सलोपस्य अपवादः इय इति, नाम यास् इति सकारान्तस्य इयादेशविधानसामर्थ्यादेव सकारलोपं बाधित्वा प्रागेव यास् इति सकारान्तस्य इयादेशो न भवति इत्यर्थः। एवं खलु इति अत्र वक्तुम् इष्यते। नाम अत्र यथा विग्रहः कृतः एव अस्ति अस्माभिः, अतः यास् इयः, अत्र यास् इति सकारान्तस्य, नाम यास् इति अधुना सकारान्तं पदं स्वीक्रियमाणं वर्तते, षष्ठ्यन्तं, लुप्तषष्ठ्यन्तं। सम्यक्, तत्रैव समाधानम् अस्ति। कथयति यास् इति सकारान्तस्य इयादेशविधिसामर्थ्यादेव, नाम प्रकृते इयादेशविधानसामर्थ्यादेव सकारलोपं बाधित्वा, नाम लिङस्सलोपो नन्त्यस्य इत्यनेन यः सकारलोपः अत्र प्राप्तः भवति तं प्रबाध्य प्रागेव यास् इति सकारान्तस्य, नाम बाधित्वा पूर्वमेव अत्र यास् इति सकारान्तस्य इयादेशः भवति इत्यर्थः। नाम सकारान्तस्य स्थाने अत्र इयादेशः भवति इति भावः। कथयति तथा च सकारावस्थायाम् अवर्णात् परत्वाभावेन, नाम सकारावस्था अत्र वर्तते, एवं खलु, यस्य स्थाने इयादेशः कर्तव्यः वर्तते। तर्हि सकारावस्थायाम् अवर्णात् परत्वाभावेन, नाम अवर्णात् परत्वं न लभ्यते। कस्य, तत्र यास् इत्यस्य, नैव उस् इत्यस्य अवर्णात् परत्वाभावेन पररूपस्य अप्रवृत्तिरिति भावः। तदा उस्य पदान्तात् इत्यस्य कृते तत्र निमित्तमेव न लभ्यते। निमित्तं यदि न लभ्यते तर्हि पररूपमपि न भवति, अप्रवृत्तिरेव भवति इति भावः। समीचीनं। कथयति अग्रे, आं तर्हि एतावता वस्तुतः समाधानं सम्पन्नं वर्तते। अग्रे तु किञ्चिदिव इतोपि विशेषः वक्तव्यः वर्तते। नाम अतः यास् इयः, एवं रीत्या अतो येयः इत्यस्य विभागः, पदच्छेदः कर्तव्यः। सः पदच्छेदः कथं,
नाम तत्र सन्धिकार्यं कथम् इति तु तद्विषये जिज्ञासा यदि स्यात् तस्याः जिज्ञासायाः तु परिहारः वक्ष्यते, अचिरेण एव वक्ष्यते। परन्तु तत्र तन्नाम यदि अतः यः यास् तस्य यासः इय भवति इति यास् इति सकारान्तस्य इ आदेशविधानसामर्थ्यादेव लिङ्गः सलोपोऽनन्त्यस्य इति न प्रवर्त्स्यति, तस्य प्रवृत्तिरेव अत्र न भविष्यति। या इति अकारान्तः न लप्स्यते, सकारान्तः लप्स्यते, तस्मात् अतो ये क्षन्तव्यः उस्य पदान्तात् इत्यस्य प्रवृत्तिरेव न भविष्यति, यतोहि तस्य कृते अकारान्तता खलु अपेक्षिता अस्ति। अपदान्तात् अवर्णात् उसि परे पररूपमेकादेशः स्यात् इति उच्यते तत्र, वा न वा? अतः समस्या परिहृता चेत् पररूपत्वं न भवति, अस्य स्थाने इयादेशः भवति, समग्र यास् इत्यस्य सकारान्तस्य स्थाने इयादेशः भवति। अतः भू इय भव इय उस् गुणः भवेय्य उस् भवेयुस् सस्य ऋत्वविसर्गे सति भवेयुः इति रूपं तत्र सिद्धं भवति। सम्यक् अग्रे कथयति, ननु यदि यास् इयः इति छेदः, एवं खलु, तदा सकारस्य ऋत्वे, एवं खलु, नाम यास् इय इत्येवं रीत्या यदि यत्र पदच्छेदः क्रियते, इदानीं तदेव नाम अतो येयः, एतस्य अतो यास् इयः, अतो यास् आम् इयः इत्येवं रीत्या यदि भवता अत्र पदच्छेदः उच्यते तर्हि कथं येयः इति श्रूयते, तदेव कथयन् अस्ति। तत्र विप्रतिपत्तिमादौ कथयन् अस्ति, नाम ननु यास् इय इति छेदः तदा सकारस्य ऋत्वे न अतो यारु इयः, सम्यक्, अर्थात् सकारस्य ऋत्वं यारु, अग्रे भो भगो इति यत्वे नाम रुस्थाने यत्वम् अतो याय इय, कथयति लोपशाकल्यस्य तस्य लोपे अतो या इय इति खलु स्यात् सूत्रं, तर्हि तु सूत्रम् एवं खलु वक्तव्यम्, अतो या इय इति एवं रीत्या सूत्रार्थः वक्तव्यः। कथयति आदुगुणे कर्तव्ये, नाम अत्र गुणः कर्तुं न शक्यते, अतो या इय इत्यत्र या इय इत्यनयोः गुणः कर्तुं न शक्यते। कुतः? यलोपस्य असिद्धत्वात्, नाम प्रकृते यलोपः यः भवति सः असिद्धः भवति, असिद्धो जायते, एवं किल इत्यत आह, यथा तदेव हर इह इत्यत्र गुणः न भवति, हरेयः इति न भवति। कथयति यलोपस्य असिद्धत्वात्, नाम पूर्वत्र असिद्धं, नाम गुणदृष्टौ लोपशाकल्यस्य इति असिद्धं खलु, अतः तेन कृतः यलोपोऽपि अत्र तद्दृष्टौ नास्ति। तर्हि यकारः तत्र व्यवधानत्वेन भवत्येव, व्यवधानत्वेन यकारः यदि भवत्येव तर्हि कथं वा तत्र गुणः कर्तुं शक्यते इति भावः। सम्यक् कथयति अत आह, नाम इत्यत आह, किमाह सन्धिरार्ष इति मूले पश्यन्तु, इत्यत्र तु सन्धिरार्षः इत्युच्यते मूले, तत्र अतो येयः इति योजने मम मोतिलाल् बनारसी दास् इति पाठे मूले किञ्चित् तत्र पाठः सम्यक् कर्तव्यः, अन्यथा भवन्तः भ्रान्तिं प्राप्नुयुः। पश्यन्तु एवमस्ति खलु पङ्क्ति, यदि तस्य पुस्तकस्य पाठः भवतां हस्ते अस्ति तर्हि एवञ्च सलोपस्य अपवादः इय, एतदनन्तरं पूर्णविरामः स्थाप्यताम्। तत्र कोष्ठकयोः सूत्रसङ्ख्या लिखिता अस्ति 2212 सु 2212, ततः कोष्ठकस्य आरम्भः यत्र भवति तत्रैव उपरि किञ्चित् अतो येयः इत्यपि लिखन्तु, स्पष्टता भविष्यति। अतः ततश्च अतो येयः इत्यत्र तु सन्धिरार्षः, एवं रीत्या एकं वाक्यं पृथक् अवगच्छन्तु, तदा व्याख्यानं पठन्तु, ततः स्पष्टता भविष्यति, अन्यथा भ्रमाय अस्ति अत्र विषयः। सम्यक् भवतु। एवं तर्हि तत्र
पश्यन्तु किमुक्तम् अतो येयः इत्यत्र तु सन्धिरार्षः व्याख्याता कथयति सन्धिरार्ष इति नाम तत्र सन्धिकार्यं नाम अतो या य इत्यत्र नाम शाकल्यलोपे सत्यपि सन्धिः आर्षत्वात् निर्वाह्यः नाम अतो यास् इयः इत्येव तत्र पदविभागः अस्ति सूत्रे तत्र यास् इति यः वर्तते तस्य यासः ऋत्वं यत्वं यलोपः सः यलोपः सिद्धः एव भवति अतः गुणः अपि भवति अतः अतो या इयः अतो येयः इत्येव तत्र श्रूयते इति भावः आर्षत्वादेव प्रकृते पूर्वत्रासिद्धम् इति न प्रवर्तते इत्यर्थः सम्यक् इत्यस्ति कश्चन विशेषः अग्रे कथयति तत्र आनेमुक् इति सूत्रे भाष्ये तु अतो या इयः क्षन्तव्यः आनेमुक् इति सूत्रे भाष्ये तु अतो या इयः इत्येव सूत्रपाठो लक्ष्यते तत्र तु अतो या इयः इत्येवमेव सूत्रपाठः वर्तते अतः तथैव यदि सूत्रपाठः तर्हि तु सन्धिः आर्षः इति वक्तव्यस्य अपेक्षा एव नास्ति तर्हि तु अतो या इयः इत्येवमेव सूत्रं तत्र पठनीयम् अतः एतादृशसिद्धान्तप्रतिपादने तत्र वस्तुतः भाष्ये पाठः अपि प्रमाणभूतः भवति अस्यां युक्तौ अतः तत्र तदेव यः यत्नः प्राचा आरब्धः नाम प्राचीनेन विदुषा आरब्धः नाम तत्र परत्वात् अथवा नित्यत्वात् वा अस्य तत्र नाम पररूपं न भवति अपि तु इयादेशः एव भवति इति यदुक्तं तस्य किञ्चित् परिष्कारः कृतः अस्ति तावदेव इतोपि किञ्चित् अग्रे गत्वा विचिन्त्य उपायान्तरेण तत्र सर्वात्मना उस्य पदान्तात् इति अन्तरङ्गं यद् वर्तते तद् मूलतः एव तस्य अप्रवृत्त्यर्थम् उपायः कृतः वर्तते अदन्तमङ्गमेव यथा न लभ्येत तदर्थं तत्र यत्नः कृतः वर्तते इति भावः अतः प्रकृते अदन्तम् अङ्गमपि न लभ्यते एवं खलु अग्रे कथयति तर्हि एतावता किं सिद्धम् एतावता प्रथमपुरुषः सिद्धः भवेत् भवेतां भवेयुः इति भवेत् भवेतां भवेयुः इत्यर्थः अस्तु इदानीं मध्यमपुरुषः तत्र वर्तते तत्र कथयति किं भवेरिति सिपिशपि गुणः इति कथयति नाम प्रकृते सिप् परतः वर्तते नाम भूधातोः सिप् प्रत्ययः विधीयते शप् इति विकरणप्रत्ययः आगच्छति भू अ सि गुणः भव नाम भो असि अग्रे कथयति अवादेशः भव असि भवसि कथयति इतश्च इति इकारलोपः इतश्च इत्यनेन इकारस्य लोपः च अत्र क्रियते किमायातं भव स् यासुडागमः भवयास् स कथयति सकारस्य लोपः कस्य सकारस्य तत्र लिङ्गस्सलोपो अनन्त्यस्य यासुटः यः सकारः तस्य लोपः एवं खलु अतः भव यास् कथयति इयादेशः भव भव इय स् आदुगुणः भवेय स् यलोपः लोपो विवर्वलि भवेस् ऋत्वविसर्गौ भवेः नाम सिपः यः स् तस्य स्थाने ऋत्वं तस्य च विसर्गत्वं भवेः इति रूपं तत्र सिद्धं भवति एवं खलु कथयति एवं थसः तमादेशे एवं खलु नाम अत्र यः थस् वर्तते अत्र नाम अग्रिमरूपं यद् वर्तते सिप्थस् मध्यमपुरुषस्य द्विवचनं
तस्थस्थमिवान्तान्तन्तामः इत्यनेन तमादेशः का स्थितिः जायते भू तम् एवं थसः तमादेशे थस्य तादेशे च बहुवचनस्यापि युगपत् कथयन् अस्ति थस्य स्थाने त इति आदेशे भवेतं भवेत इति रूपद्वयं नाम अत्रापि तदेव पूर्वदेव यासुटः सकारस्य लोपः या इत्यस्य इयादेशः गुणः यलोपः थसः तमादेशः थस्य च तादेशः अतः भवेतं भवेत इति मध्यमपुरुषे रूपद्वयं लभ्यते सम्यक् उत्तमपुरुषस्य एकवचने तु भवेयम् इति रूपम् उक्तं वर्तते सम्यक् तत्र भू इत्यस्मात् मिप् इति प्रत्ययः कथयति मिपि अमादेशः इति भू अम् अग्रे कथयति शप् भू अम् गुणः भो अम् अवादेशः भव अम् यासुट् भव यास् अम् सलोपः भव यास् क्षन्तव्यं भव या अम् इयादेशः भव इय अम् आदुगुणः भवेय अम् भवेयं तावदेव सिद्धम् अपि च उपरि थस् थ इति प्रत्ययद्वयं खलु तत्र सुडपि कर्तव्यः सुट्तिथोः एवं खलु यासुटः सकारस्य सुटश्च सकारस्य युगपत्लिङ्गः सलोपोऽनन्त्यस्य इत्यनेन लोपः अवगन्तव्यः तत्र अविशेषत्वान्नोक्तम् अध्येतारः स्वयमेव ज्ञास्यन्ति इति कृत्वा सम्यक् एवञ्च मिपि भवेयम् इत्यपि तत्र रूपम् अस्माभिः साधितम् सम्यक् ततः अग्रे कथयति वस् शप् गुणावादेशौ इत्यस्ति नाम वस् शप् नाम वस् उत्तमपुरुषस्य द्विवचने भू वस् भू शप् वस् भू अवस् भो अवस् गुणः अवादेशः भव भव अवस् भव वस् कथयति नित्यं इदः इति सकारलोपः एवं किल क्षन्तव्यः भव वस् इति किल यासुडागमः अपि कर्तव्यः खलु तदपि कथयन् अस्ति अग्रे तर्हि भव व इत्यवस्थायां यासुट् भव याव भव यास्व यासुडागमः यासुट् परस्मैपदेषु धात्वम् इच्छा ततः सलोपः भव या व इयादेशः भव यास् भव इय भव इय व गुणः भवेय व तदेव आदुगुणः कथयन् अस्ति भवेय व यलोपः भवेव इति रूपं सिद्धं भवति अग्रे कथयति एवम् असि भवेम इति रूपम् एवं खलु मसि परतः भवेम यत्किमपि परिवर्तनं नास्ति प्रत्ययमतिरिच्य प्रत्ययगतं प्रत्ययस्य एव परिवर्तनम् अस्ति अतः भवेम इत्यपि रूपं सिद्धं भवति एवं खलु एवञ्च उत्तमपुरुषस्यापि रूपाणि सिद्धानि तर्हि कथम् एकवारम् आवर्तनं कुर्मः रूपाणां तत्र भवेत् भवेतां भवेयुः भवेः भवेतं भवेता भवेयं भवेव भवेम इत्येवं रीत्या रूपाणि कथयति व्याख्याता इति विधिलिङ् प्रक्रिया इमानि च रूपाणि मूलेऽपि प्रदत्तानि भवेयुः भवेः भवेतं भवेत भवेयं भवेव भवेम इत्यादीनि इति विधिलिङ् प्रक्रिया नाम विधिलिङ् लकारः एतावता प्रकृते सम्पन्नो भवति इति भावः समीचीनं ततः तत्र अग्रे उच्यते अथाशीर्लिङ् विशेषमाः आशीर्लिङ्लकारस्य क्रमः अस्ति अधुना यतोहि लिङ्
श्राद्धादिषु तु भवत्येव आशीर्वादे अपि आशीर्वादार्थे अपि भवति परन्तु आशीर्वादार्थे भवति इति तु विधिनिमन्त्रणमन्त्रणाधीष्टसम्प्रश्नप्रार्थनेषु लिङ् इत्यत्र तु नोक्तम् अस्तु तत्र नोक्तं परन्तु अधुना उच्यमानं वर्तते एवं किल तदेव कथयति अथाशीर्लिङि विशेषमाह नाम विशेषं कथयति किं कथयति तच्च वर्तते एवं लिङाशिषि इति सूत्रमेव अस्ति सूत्रे द्वे पदे स्तः नैव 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 इदं भिन्नं क्षन्तव्यः अहमेव भ्रान्तः आशीर्वादार्थे लिङ् भवति इति पूर्वमुक्तं केन आशिषि लिङ् लोटौ इति प्रकृतसूत्रेण तु भिन्न एव विशेषः उच्यमानः वर्तते अस्तु सूत्रमारब्धमस्ति लिङाशिषि इति तत्र सूत्रे द्वे पदे स्तः लिङ् इति प्रथमं पदं वर्तते आशिषि इति च अपरं पदं वर्तते सम्यक् तत्र कथयति लिङ् इति लुप्तषष्ठीकं पदं वस्तुतः लिङ् इति यत् श्रूयते यत्र विभक्तिः न श्रूयमाणा वर्तते वस्तुतः तत्र षष्ठी वर्तते परन्तु षष्ठ्याः तत्र लुक् जातः वर्तते लोपः जातः वर्तते लुप्तषष्ठीकं पदम् अग्रे कथयति तिङ्क्षित् सार्वधातुकम् इत्यतः तिङित्यनुवर्तते तस्मात् तिङ् इत्यस्य अनुवर्तनं भवति कथयति तदाह आशिषि लिङस्तिङिति मूले पश्यामः आशिषि लिङस्तिङ् आर्धधातुकसंज्ञः स्यात् इति आशीर्वादार्थे लिङः स्थाने यः तिङ् विधीयते तिप्तस्य सिप्तस्थामिपस्मस् अथवा आत्मनेपदी यदि धातुः तर्हि त आताञ्झ इत्यादिकं किमपि तस्य आर्धधातुकसंज्ञा भवति अतः आशीर्वादार्थे यः लिङ् विधीयते सोऽपि आर्धधातुकलकारः वर्तते इति स्मर्तव्यम् सम्यक् इत्यस्ति पठितम् अग्रे कथयति सार्वधातुकसंज्ञापवादः नाम सार्वधातुकसंज्ञायाः अयम् अपवादः भवति तिङ्क्षित् सार्वधातुकम् इत्यनेन सार्वधातुकसंज्ञा खलु प्राप्ता भवति परन्तु लिङः स्थाने यः तिङ् विधीयते सः आर्धधातुकसंज्ञकः न सः सार्वधातुकसंज्ञकः एव सम्यक् अग्रे कथयति ततश्च सार्वधातुकसंज्ञाकार्यं शबादि न भवति एवं किल शबादिकम् अत्र न भवति इति भावः यतोहि सार्वधातुकपरकत्वम् अपेक्षितं भवति तदर्थम् अतः शपः प्रवृत्तिरेव अत्र न भवति इति भावः सम्यक् तर्हि आशीर्वादार्थे यः लिङ् प्रयुज्यमानः वर्तते तत्र शप् विस्मर्तव्यः एव तद्भिन्नार्थे विधिलिङ्गी तु सार्वधातुकत्वम् अस्ति एव अतः तत्र तु शप् भवत्येव विहितश्च अस्माभिः एवं खलु अग्रे सूत्रमुच्यते किं किदाशिषि इति पुनः कश्चन विशेषः अत्र उच्यते सूत्रे द्वे पदे स्तः प्रथमं तत्र भवति पदं कित् अपरञ्च पदं भवति आशिषि इति तत्र कित् इति प्रथमान्तं भवति आशिषि इति सप्तम्यन्तं भवति सप्तमीविभक्तेः एकवचनान्तं भवति आशिष इति शब्दस्य ततोपि मूलतः आशिष इति भवति तत्र सकारस्य षत्वं भवति सम्यक् प्रकृते किं किम् अनुवर्तते इति कथयति अग्रे व्याख्याता लिङस्युट् इत्यतः लिङः इत्यनुवर्तते लिङः इत्यस्य अनुवर्तनं भवति ततः कथयति यासुट् परस्मैपदेषु उदात्तो ङिच्च इत्यस्मात् यासुट् इति च नाम तस्मात् यासुट् इत्यस्य च अनुवर्तनं भवति ततः उच्यते आशिषि लिङ् इति
आशिषि लिङ् इति मूले पश्यामः। कथयति आशिषि लिङः यासुट् कित् स्यात्, परन्तु आशीर्वादार्थे एव यः विहितः लिङ् तत्र यः विहितः सुट्, यतः सुट् तु अविशेषेण विहितः, सः तु आर्धधातुके परतः न भवति इति नास्ति, सार्वधातुके परतः न भवति इति नास्ति, उभयत्रापि भवति इति भावः। अतः आशिषि लिङः यासुट् यः वर्तते सः कित् स्यात्, नाम कित् भवति इति भावः। तस्य किद्वद्भावस्य प्रयोजनं तु तदेव भूयात् इत्यादिषु प्राप्यमाणः यः गुणः तस्य क्ङिति च इत्यनेन निषेधः। स च निषेधः अचिरेण अग्रे आरप्स्यते अस्माभिः। सम्यक् तदेव कथयन्नस्ति च व्याख्याता अग्रे, यासुट् परस्मैपदेषु इति ङित्वस्य अपवादः। अग्रे उच्यते यद्यपि ङित्वेन एव गुणनिषेधः सिद्ध्यति, सम्यक्, तथापि नाम प्रकृते यासुट् इत्यस्य ङित्त्वं खलु विहितं वर्तते केन, यासुट् परस्मैपदेषु दात्तो ङिच्च इति कथयति। तथापि इज्यात् इत्यादौ एवं खलु वचिस्वपि यजादीनां कितिति, नाम यज धातोः तत्र आशीर्लिङि सम्प्रसारणे सति इज्यात् इति रूपं भवति। तत्र कथयति वचिस्वपि यजादीनां कितिति सम्प्रसारणाद्यर्थं कित्वम् आवश्यकम्। कित्वम् आवश्यकम् इह न्याय्यत्वात् उपन्यस्तम्। नाम तत्र वस्तुतः प्रयोजनं तत्र वर्तते, ङिति परतः सम्प्रसारणं न भवति, तदर्थं कित् परकत्वम् अपेक्षितं, तच्च वचिस्वपि यजादीनां किति इत्यनेन सूत्रेण एव शक्यं विधातुं, वा न वा। अतः तत्र अस्य यासुटः कित्वम् अतिदिश्यते किदाशिषि इत्यनेन। यासुट् कित् स्यात्, तत्र यज् धातोः तदेव आशीर्वादार्थे अथवा यासुटि परतः सम्प्रसारणं भवति। यकारस्य इकारः भवति, सम्प्रसारणाच्च इत्यनेन पूर्वरूपं भवति इज् इति लभ्यते। अतः इज्यात् इति रूपं तत्र सिद्धं भवति। तच्च अनुपदमेव अग्रे पठिष्यते, सः च धातुः अग्रे ग्रन्थे पठिष्यते। तत्र इतोपि स्फुटः विषयः भविष्यति। परन्तु सद्यः कित्करणस्य प्रयोजनमत्रैव स्पष्टीकृतं, तेन अग्रे विषयः भ्रान्त्यै न स्यात् इति तत्र ज्ञातं भवति। सम्यक्। अग्रे कथयति अथ आशिषि लिङस्तिपि, नाम आशीर्वादार्थे यः लिङ् तस्य तिप् भवति। का स्थितिः, भू ति कथयति आर्धधातुकत्वात्। आर्धधातुकत्वं केन विहितं, लिङाशिषि इत्यनेन। शबभावे नाम शप् तत्र न प्रवर्तते, यतोहि सार्वधातुकपरकत्वम् अपेक्षितं, तदा एव शप्, अन्यथा न। कथयति इतश्च इति इकारलोपे, इतश्च इत्यनेन इकारस्य लोपः भवति। एवं खलु यासुडागमे, नाम यासुडागमः तत्र भवति केन, यासुट् परस्मैपदेषु दात्तो ङिच्च, परस्मैपदसंज्ञकश्च परतः अस्ति एव। कः त् इति, कस्य सकाशात् लब्धः, ति इत्यस्य सकाशात् लब्धः। एकदेशविहृतन्यायेन त् इत्यपि आर्धधातुकसंज्ञकः अस्ति एव। कथयति यासुडागमे का स्थितिः जाता, भू यास् त्। कथयति अतः परत्वाभावात् सार्वधातुकत्वाभावाच्च इयादेशाभावे, नाम अतः परत्वं नास्ति कस्य, यास् इत्येतस्य। अयं तु ऊकारः, नाम भू इत्यत्र यः ऊकारः वर्तते तस्मात् परत्वं भजते। कथयति इयादेशाभावे, नाम तत्र इयादेशः न भवति। कथयति सुटि, सुट् तु भविष्यति, सुट् तिथोः इत्यनेन।
सम्यक्। सुषिद्धोः इत्यत्र च आर्धधातुकत्वं वा सार्वधातुकत्वं वा इति नास्ति। लिङ्गस्तकारथकारयोः सुट् स्यात् तावदेव। सुटि नाम सुडपि अत्र भवति। का स्थितिः जायते? भूयाससत् इति स्थिते। भूयाससत् इत्यत्र प्रथमः सकारः यः अस्ति सः यासुटः अङ्गभूतः, द्वितीयश्च यः सकारः वर्तते सः सुटः अङ्गभूतः अथवा सुटः अवयवः। कथयति इति स्थिते प्रक्रियामाह नाम अस्यां स्थितौ अत्र प्रक्रियां कथयति। प्रक्रियाञ्च एवं कथयति। कथं कथयति? स्कोरिति सलोपः मूले पश्यन्तु। स्कोः संयोगाद्योरन्ते च इति सलोपः। कोऽर्थः? पदान्ते झलिच परे यः संयोगः तदाद्योः सकारककारयोः लोपः स्यात् इति च अस्माभिः पूर्वं सूत्रं पठितं वर्तते। एवं खलु? पदान्ते झलिच परे यः संयोगः सः तदाद्यः नाम तत्संयोगादिः यदि कश्चन सकारः यदि वा ककारः तस्य लोपः भवति। एवं खलु? कथयति लिङ्गस्सलोप इत्यस्य सार्वधातुकविषयत्वात् स्कोः इति सुटः पदान्तसंयोगादिलोपात् संयोगादित्वात् लोपः नाम लिङ्गस्सलोपः इत्यस्य नाम लिङ्गस्सलोपोऽनन्त्यस्य इति सूत्रं यदुक्तं तत्तु सार्वधातुके परतः एव लोपं कर्तुं शक्नोति लिङ्गः अनन्त्यस्य सकारस्य। अत्र तस्य प्रवृत्तिः नास्ति। कुतः? अत्र तु परतः आर्धधातुकसंज्ञकः वर्तते। अतः कथयति स्कोः इति सुटः स्कोः संयोगाद्योरन्ते च इत्यनेन सुटः नाम भूयाससत इत्यत्र द्वितीयः यः सकारः वर्तते तकारात् पूर्वं च विद्यमानः यः सकारः वर्तते तस्य कथयति पदान्तसंयोगादित्वात् पदान्ते संयोगः वर्तते तस्य आदौ च अयं सकारः वर्तते लोपः भवति। किमवशिष्टं? भूयास् एवं खलु? सुटः सकारः गतः। अधुना यासुटः सकारः अवशिष्टः। तत्र कथयति ततो यासुटः सस्यापि नाम यासुट् इत्यस्य यः सकारः तस्यापि पदान्तसंयोगादित्वादेव लोपः इति नाम पदान्तसंयोगादित्वादेव तत्र लोपो भवति इति भावः। अतः अधुना तत्र यः यासुटः सकारः वर्तते सोऽपि नावशिष्यते। अतः तत्र भूयात् इति लभ्यते। परन्तु ततः पूर्वं कथयति किञ्चित् पश्यामः। न तु झलपरसंयोगादित्वेन यासुटः सस्य एवं खलु? यासुटः सस्य लोपे सुटः सस्य पदान्तसंयोगादित्वात् लोपः इत्युक्तम्। अत्र किमुक्तं? पदान्तसंयोगादित्वादेव लोपः इत्युक्तं। सुटः अपि पदान्ते संयोगः वर्तते। अतः पदान्ते विद्यमानस्य संयोगस्य आदिः अयं सकारः लभ्यते। अतः तस्य लोपः भवति। किञ्च यासुटः इत्यत्र यः सकारः वर्तते सुटः सकारानन्तरं सः यासुटः सकारोऽपि पदान्ते विद्यमानस्य संयोगस्य आदौ लभ्यते। अतः पदान्तसंयोगादित्वादेव उभयत्र लोपः उक्तः वर्तते। तत्र उच्यते नाम झल्परसंयोगादित्वेन यासुटः सस्य लोपे सुटः सस्य पदान्तसंयोगादित्वात् लोपः इति युक्तं नाम इति युक्तं नास्ति। न तु इत्येवं रीत्या आरब्धवान् वर्तते। नाम न तु झल्परसंयोगादित्वेन झल्कः भूयाससत् इत्यत्र झल्कः तकारः कथयति यासुटः सस्य लोपे नाम तस्मिन् झलिपरतः संयोगः कयोः मध्ये? सकारयोः नाम द्वयोः सकारयोः। कथयति यासुटः सस्य लोपे सुटः सस्य ततः सुटः स इति अवशिष्टः तस्य सस्य तु पदान्तसंयोगादित्वात् लोपः इति युक्तम्।
नाम इति एवं रीत्या न वक्तव्यं। कुतः कथयति तथा सति नाम यदि तथा कथयन्ति भवन्तः नाम या सुटः सकारलोपं तु झलपरकत्वात् लोपयन्ति, सुटः सलोपं च तत्र पदान्ते पदान्तसंयोगादित्वात् लोपयन्ति इति चेत् तथा न वक्तव्यं। यदि तथा उच्यते तर्हि किं स्यात् तदेव कथयति तथा सति झलपरसंयोगादिलोपस्य असिद्धत्वेन झलपरतः संयोगादिलोपः यः कृतः झलिपरतः तकारं झलं मत्वा सकारद्वयस्य संयोगस्य आदिः यः सकारः तस्य यः लोपः कृतः तदेव तत्रैव उच्यते। नाम झलपरसंयोगादिलोपस्य असिद्धत्वेन नाम सः लोपः असिद्धः कस्य दृष्टौ संयोगान्तलोपः नाम संयोगान्तस्य लोपः इत्यस्य दृष्टौ कथयति असिद्ध किं कथयति झलपरसंयोगादिलोपस्य असिद्धत्वेन संयोगान्तलोपापत्तेः नाम संयोगान्तलोपस्य आपत्तिः स्यात् नाम तकारः एव ततः गच्छेत् वा न वा तकारस्य एव तत्र लोपः स्यात् संयोगान्तस्य लोपः इत्यनेन कुतः झलपरसंयोगादिलोपः यः विहितः केन कोः संयोगाद्योरन्ते च इत्यनेन तस्य असिद्धत्वं स्यात् असिद्धत्वात् च संयोगान्तस्य लोपः इत्यस्य प्रवृत्त्या तकारः एव गच्छेत् संयोगान्तलोपस्तु अत्र न चापेक्षितः अत्र तु संयोगादिलोप एव अपेक्षितः अतः संयोगादिलोपसामर्थ्यात् अथवा लोपविधानात् प्रकृते अन्त्यः यः तकारः सः तकारः सुरक्षितः तिष्ठति एवं खलु। अतः भूयात् इति रूपं सिद्ध्यति तद् अग्रे कथयिष्यति इतोपि परन्तु सद्यः सिद्धान्ते एव अस्माकं वर्तते चर्चा जायमाना एवं किल। अग्रे कथयति भ्रष्ट इत्यादौ सावकाशस्य प्राक्तनमेव विषयं प्रपञ्चयन् अस्ति। भ्रष्ट इत्यादौ सावकाशस्य झलपरसंयोगादिलोपस्य केन स्कोः संयोगाद्योरन्ते च तत्र झलपरकत्वे सत्यपि संयोगादिलोपः भवति खलु। अतः तस्य चारितार्थ्यं भ्रष्ट इत्यादिषु वर्तते। भ्रस्ज् इति धातुः तत्र भवति एवं खलु। क्तप्रत्ययः क्रियते क्तप्रत्ययः झल्त्वेन आश्रीयते तस्मिन् झलिपरतः सकारजकारयोः यः संयोगः तत्संयोगादेः सकारस्य लोपः भवति। अतः तत्र तादृशसकारस्य सावकाशत्वं भवति तदेव कथयति। भ्रष्ट इत्यादौ सावकाशस्य झलपरसंयोगादिलोपस्य संयोगादिलोप अभावकत्वात् एवं खलु न संयोगादिलोप अभावकत्वात् इति शब्दरत्ने विस्तरः। एवं खलु नाम संयोगान्तलोपः अत्र भवेत् यदि वयं तत्र एकं नाम यासुटः सकारं तु झलपरकत्वेन नाम झलिपरतः संयोगादेः लोपः भवति इत्येवम् आश्रयेम। सुटः च सकारं तदेव पदान्ते विद्यमानः यः संयोगः तदाद्यस्य सकारस्य लोपः भवति इत्येवं यदि आश्रयेम तथा चेत् झलपरसंयोगादिलोपस्य असिद्धत्वेन संयोगादिलोपस्य एव प्राप्तिः स्यात् तेन तकारः लुप्येत इति भावः। अपि च तत्र झलपरसंयोगादिलोपः यः वर्तते तस्य तु भ्रष्ट इत्यादौ सावकाशत्वं वर्तते। अतः तादृशस्य झलपरसंयोगादिलोपस्य संयोगान्तलोप अबाधकत्वात् नाम संयोगान्तलोपस्य अबाधकत्वं वर्तते। संयोगान्तलोपं प्रबाध्य संयोगादिलोपः को संयोगाद्योरन्ते च इत्यत्र प्रवृत्तिं नार्हति। अतः प्रकृते तस्य नाम भ्रष्ट इत्यादिषु सावकाशत्वं वर्तते इति कृत्वा प्रकृते संयोगान्तस्य लोपः इत्यस्य बाधः तेन कर्तुं न शक्यते। अतः प्रकृते भूयास्त इत्यत्र तकारस्य एव लोपः स्यात् संयोगान्तस्य लोपः इत्यनेन इष्टं तु न लप्स्यते अनिष्टमेव लप्स्यते। अतः अत्र सकारद्वयस्यापि निवृत्तिः पदान्त संयोगादिसकारलोपत्वेन एव वक्तव्या इति भावः। शब्दरत्नस्थः अयं विषयः नाम प्रौढमनोरमा व्याख्यानं कौमुद्याः
तस्य व्याख्यानस्यापि व्याख्यानं शब्दरत्नव्याख्यानं प्रसिद्धं व्याख्यानम् एवं खलु। तत्र अयं विषयः विस्तरेण उक्तः वर्तते। तत एव च एतस्य विचारस्य सङ्कलनं व्याख्यात्रा कृतं। यद्यपि मूले तु तावत् व्याख्यानं नास्ति, मूले तु मुख्यः विषयः यः अपेक्षितः स एव समासेन उक्तः वर्तते। समीचीनं। कथयति अग्रे, एवञ्च भूयासस्त् इति स्थिते इत्यवस्थायां सकारद्वयस्य निवृत्तौ केन स्कोः संयोगाद्योरन्ते च इत्यनेन सकारद्वयस्यापि निवृत्तिः क्रियते। भूयात् इति रूपं, भूयात् इत्यस्य रूपस्य तत्र प्रवृत्तिः अथवा तद्रूपम् अत्र लभ्यते इति भावः। सम्यक्। कथयति, तत्र सार्वधातुकार्धधातुकयोः इति गुणे प्राप्ते नाम भूयात् इत्यत्र सार्वधातुकार्धधातुक इत्यनेन गुणः खलु प्राप्तः भवति वानवः। तथा चेत् भूयात् इति अनिष्टं क्षन्तव्यः इति अनिष्टं रूपं स्यात्। तदिदं तु अनिष्टं रूपं नापेक्षितम् एवं खलु। अतः कथयति, तत्र सूत्रं कथयति, नाम सार्वधातुकार्धधातुक इत्यनेन यः गुणः प्राप्तः सः अत्र भवितुं नार्हति। कुतः? ङिति चैत्यनेन निषेधः करिष्यते। कितपर्कत्वं च अत्र अस्माभिः सम्पादितम् एव वर्तते। आदौ एव तदर्थं वयं किदाशिषि इत्येतं सूत्रम् अत्र आहूतवन्तः स्मः। एतेन तदेव आशिषि लिङ्गः यासुट् कित् स्यात् इति। आशीर्वादार्थे यः लिङ् तत्र यासुट् यः विधीयते तस्य यासुटः कित्वत्वं नाम कित्वं तत्र पूर्वमेव अतिदिष्टं पठितम् अस्ति अस्माभिः। इदानीं किति परतः प्रकृते गुणस्य निषेधः केन कर्तव्यः तत्तु सूत्रम् अस्माभिः पठनीयं वर्तते। श्रुतपूर्वं सूत्रं निश्चयेन भवतां स्यात्, प्रसिद्धं च सूत्रम्। अष्टाध्याय्याः अत्यारम्भस्थेषु सूत्रेषु एव इदमपि सूत्रं भवति। सम्यक्। तत्र कथयति, नाम विग्रहम् आदौ प्रस्तौति। यद्यपि सामान्येन सूत्रं दृष्ट्वा तु भासति ङिति इति सप्तम्यन्तं सूत्रं च क्षन्तव्यः ङिति इति सप्तम्यन्तं पदं च इति च भवति अव्ययम्। आहत्य प्रकृते सूत्रे द्वे पदे स्तः। सम्यक्। अत्र सूत्रयोः प्रथमं यत् पदं वर्तते तस्य विग्रहः उच्यमानः वर्तते अग्रे व्याख्यात्रा। सम्यक्। किमुच्यते इति चेत् ग क ङ येषां समाहारद्वन्द्वः नाम ङिति च इत्यत्र ङिति इति यत् पदं वर्तते प्रथमं सप्तम्यन्तं तस्य विग्रहविषये इदमुच्यमानं वर्तते। क्षन्तव्यः ग क ङ येषां समाहारः अर्थात् गच कच ङच गकङ् एवं रीत्या समाहारद्वन्द्वं चेत् तत्र समाहारद्वन्द्वश्चेत् नपुंसकलिङ्गम् एकवचनमेव भवति इति वयं जानीमः। सम्यक्। कथयति, कात् पूर्वं गकारस्य चर्त्वेन निर्देशात् गकङ् च इत् यस्य इति विग्रहः। एवं खलु। नाम प्रकृते
द्वितीयः यः ककारः श्रूयते तस्मात् पूर्वं यः गकारः वर्तते तस्य चर्त्वेन निर्देशः कृतः वर्तते मूलसूत्रे इति भावः। ग क ङ इति वर्णत्रयं तत्र विवक्षितं वर्तते। तत्र ककारः परतः वर्तते, स च खर् प्रत्याहारे अन्तर्भवति, अतः खरिपरझलाञ्चरः स्युः इत्युच्यते किल। अतः तादृशे खरिपरतः गकारः यः झल्वर्णः तस्य ककारः एव तत्र श्रूयते। अतः कङ इति वर्णत्रयं यत् श्रूयमाणं वर्तते सूत्रे, तत्र प्रथमः क इति क इति न, वस्तुतः ग इति वर्तते। चर्तो कारणात् तत्र गकारत्वेन श्रूयमाणः वर्तते इत्यर्थः। एवं खलु कथयति चर्त्वेन निर्देशात् कथयति ग क ङ च इत यस्य इति विग्रहः। एवं रीत्या बहुव्रीहिः अत्र अस्ति। ग क ङ च इत यस्य इति विग्रहः। तर्हि कथयति द्वन्द्वान्ते श्रूयमाणः इच्छब्दः प्रत्येकम् अन्वेति। अयं न्यायः अस्माभिः पूर्वमपि श्रुतः अस्ति। द्वन्द्वादौ द्वन्द्वमध्ये द्वन्द्वान्ते च श्रूयमाणं पदं प्रत्येकम् अन्वेति, नाम प्रत्येकं सम्बध्यते इति भावः। सम्यक् कथयति तथा च गिति किति ङिति चेति लभ्यते इति। नाम ङिति इत्यनेन आहत्य अर्थः कः लभ्यते? गिति किति ङिति च इति। एवं खलु कथयति निमित्तसप्तम्येषा, एषा निमित्तसप्तमी वर्तते। अर्थात् तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यादि परिभाषा या वर्तते सा परिभाषा अत्र प्रवर्तते इति। सम्यक् अग्रे कथयति इको गुणवृद्धिः इत्यनुवर्तते। इको गुणवृद्धिः इति समग्रमपि सूत्रमत्र लभ्यते। कथयति तत्र अग्रे चकारः इत्यर्थे। एवं खलु इको गुणवृद्धि इति अनुवर्तते चकारः इत्यर्थे। इतः अग्रे पूर्णविरामः न स्यात् वा इति मम भाति। इको गुणवृद्धिः इति अनुवर्तते तत्सत्यं, परन्तु चकारः अत्र पठितः खलु, तदेव कथयति चकारः इत्यर्थे इकः इत्युच्चार्ये विहिते इति लभ्यते इति। प्रायः पूर्णविरामः न स्यात्, अन्यथा वाक्यसङ्गत्यर्थं क्लेशः अस्ति अत्र। अतः पाठभेदः अपि अत्र द्रष्टव्यः स्यात्। एवं खलु इको गुणवृद्धिः नाम ङिति च, नाम अत्र तदेव इको गुणवृद्धिः इत्यनुवर्तते इति खलु उक्तं। वस्तुतः न धातुलोपार्धधातुके इत्युच्यते पूर्वं। वृद्धिरादे च देङ्गुणः न धातुलोपार्धधातुके ङिति च पञ्चममेव सूत्रम्, अष्टाध्याय्याः वर्तते खलु। एवं किल ङिति च परतः तत् गुणवृद्धिः न भवतः इति। ङितः अपि परिगणनार्थं तत्र चकारग्रहणं कृतमस्ति इति भावः। अतः तत्र उच्यते इको गुणवृद्धिः इत्यनयोः तु अत्र सम्बन्धः अस्ति एव। ततः अग्रे उच्यते चकारः इत्यर्थे, नाम चकारः यः वर्तते तस्मिन् अर्थे इकः इति उच्चार्ये विहिते इति लभ्यते। इति परतः च यः इक् तस्य इकः गुणवृद्धिः न भवतः कथयति इकः इति उच्चार्ये विहिते इति लभ्यते। नाम उच्चारणं कृत्वा यत्र गुणवृद्धिः विधीयेते इति भावः, इति अर्थः अत्र प्राप्तः भवति इति भावः। सम्यक् अस्तु। अग्रेपि अत्र अनुवृत्तिविषये कथयिष्यति न धातुलोपार्धधातुके। गतपङ्क्तिद्वयं त्रयं यदस्ति तदपि पुनः एकवारं सूक्ष्मतया विचार्य वयम् अग्रे द्रक्ष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरदिवं
तोष्टुय्यमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च भुवादिप्रकरणस्यास्य अस्माकं क्रमे अयं तत्र षड्विंशतितमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः। षड्विंशतितमः इति न सप्तविंशतितमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।